श्रीलक्ष्मी द्वादशनामस्तोत्रम्। श्रीदेवी प्रथमम् नाम, द्वितीयममृतोद्भवा, तृतीयम् कमला प्रोक्ता, चतुर्थम् लोकसुन्दरी, पञ्चमम् विष्णुपत्नी च, षष्ठम् स्यात् वैष्णवी तथा, सप्तमम् तु वरारोहा, अष्टमम् हरिवल्लभा, नवमम् शार्ङ्गिणी प्रोक्ता, दशमम् देवदेविका, एकादशम् तु लक्ष्मी स्यात्, द्वादशम् श्रीहरिप्रिया, द्वादशैतानि नामानि, त्रिसन्ध्यम् यः पठेन्नरः, आयुरारोग्यमैश्वर्यम् तस्य पुण्यफलप्रदम्, द्विमासम् सर्वकार्याणि, षण्मासाद्राज्यमेव च, संवत्सरम् तु पूजायाः, श्रीलक्ष्म्याः पूज्य एव च। लक्ष्मीम् क्षीरसमुद्रराजतनयाम्, श्रीरङ्गधामेश्वरीम्, दासीभूतसमस्तदेववनिताम्, लोकैकदीपाङ्कुराम्, श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधराम्, त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम्, वन्दे मुकुन्दप्रियाम्। लक्ष्मीम् क्षीरसमुद्रराजतनयाम्, श्रीरङ्गधामेश्वरीम्, दासीभूतसमस्तदेववनिताम्, लोकैकदीपाङ्कुराम्, श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधराम्, त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम्, वन्दे मुकुन्दप्रियाम्।